श्री श्रीगणपति अथर्वशीर्षम् ॐ गङ्गणपतये नमः ॐ भद्रं कर्णेभिः शृणुयां देवाः भद्रं पश्चेमाक्षभीर्यजत्राः धिरैरङ्गैस्तुष्टुवाङ्सस्तनूभिः देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्तिनस्तार्क्षो अरिष्टनेमि स्वस्तिनो बृहस्पतिर्दधातु ॐ शान्तिः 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 हरि ओ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं <tum> साक्षादात्मास्